परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संनियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनादत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्यन् सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरुत यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते
विशिष्यते ध्यानात् कर्मफलत्यागः ज्ञानत्यागफलत्यागः त्यागात् शान्तिरनन्तरम् त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् अद्वैषा सर्वभूतानां मैत्रः कर्ण एव च मैत्रः करुणेव च निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः समदुःखसुखक्षमी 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 सन्तुष्टः सततं योगी सन्तुष्टं सततं योगी यातात्मा दृढनिश्चयः यादात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः योऽद्मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको यस्मान्नो द्विजते लोको लोकान्नो द्विजते जयः लोकान्नो द्विजते जयः हर्षामर्षभयोद्वेगैः दशामर्षद्वयोद्वेगैः मुक्तो यस्य च मे प्रियः मुक्तो यस्य च मे प्रियः अनपेक्षः शुचिर्दक्षः अनपेक्षया सुदक्षतः अनपेक्षः शुचिर्दक्षः अनपेक्षः सुदीर्दक्षः शुचिर्दक्षः शुचिर्दक्षः उदासीनो गतव्यदः उदासीनो गतव्यतः सर्वारम्भपरित्यागी सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो न हृष्यति न विद्वेष्टि यो न हृष्यति समिद्रेष्टि यो न हृष्यति न द्वेष्टि यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभपरित्यागी शुभाशुभपरित्यागी भक्तिमान् यस्य मे प्रियः भक्तिमान् यस्य मे प्रियः समशत्रौ च मित्रे च समशत्रो च मित्रे च तदा मानावमानयोः तथा मानावमानयोः शीतोष्णसुखदुःखेषु शीतोष्णसुखदुःखेषु समसत्सङ्गविवर्जितः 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 तुल्यनिन्दास्तुतिर्मौनी तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो यो न केनचित् सन्तुष्टो यो न केनचित् अनिकेतः अनिकेतः स्थिरमतिः श्रीमतिः भक्तिमान् मे प्रियो नरः भक्तिमान् प्रियो नरः यो तु धर्मामृतमिदं यो तु धर्मामृतमिदं यदोक्तं पर्युपासते यदोक्तं पर्युपासते श्रद्धदानामत्पराम श्रद्धदानामत्पराम भक्तास्तेतीव मे प्रियः भक्तास्ते प्रियः भक्तास्तेतीव मे प्रियः भक्ता